वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सर्वेषां स्वागतम्। वीडियो सर्वे अपि सुधा महोदय चिन्ता मास्तु। उमा महोदय, जयप्रिया महोदय, चैत्रा महोदय। भगिनी नेटवर्क इश्यूज भवति अतः वीडियो ऑफ करोमि अहम्। अस्तु महोदय, अस्तु महोदय। अस्तु, इदानीं वयं शेर् करोमि धातुगणपरिचयस्य विषये। राशि महोदय। नमस्ते महोदय। नमस्ते। भवती कथमस्ति? अहं सम्यक् अस्मि। भवती कथमसि? अहमपि सम्यक् अस्मि भगिनी, धन्यवादः। गणेश चतुर्थ्याः शुभाकांक्षाः। धन्यवादः भगिनी, भवती अपि गणेशचतुर्थी शुभाशयाः। धन्यवादः। अस्तु, मम गृहे ह्यः आसीत् भारतदेशे अद्य। अस्तु, धातुगणाः। पाणिनीय धातुपाठे 2000 धातवः सन्ति, किन्तु सर्वेषां धातूनां रूपाणि समानानि न भवन्ति। अत्र भेदः भवन्ति। सर्वेषु धातुषु वयं पश्यामः चेत् अत्र किञ्चित् भिन्न भिन्न रूपाणि भवन्ति एव। उदाहरणं पश्यामः। अत्र पट् इति धातुः, तस्य लट्लकाररूपं पठति। अस् अस्ति, दा ददाति, नृत् नृत्यति, आप आप्नोति, क्री क्रीणाति। अत्र किं भवति? अत्र धातुः अस्ति, तिङ् प्रत्ययः अपि अस्ति। किं भगिनि? नास्ति भगिनि, अहमपि विकरणप्रत्यय इत्येव वक्तुम् ಈಗ ಫಾರ್ಮುಲಾನ ಒಂದ್ಸಲಿ ಹೇಳ್ಬಿಡಿ ಆರಬ್ಧವತಿ ತಾದೇವ। अस्तु, अत्र धातुः अस्ति, तिङ् प्रत्ययः अस्ति, मध्ये विकरणप्रत्ययः इत्यपि अस्ति। वयं सामान्यतया किं ज्ञातवन्तः? धातुः योगः तिङ् प्रत्ययः एव तिङन्तं रूपम् इति। किन्तु तत्र तिङन्तं रूपं विकरणप्रत्ययः योजयित्वा एव भवति, केवलं तिङ् प्रत्ययः योजयित्वा न भवति। अतः अत्र समीकरणं किम् इत्युक्ते, धातुः योगः विकरणप्रत्ययः योगः तिङ् प्रत्ययः एव तिङन्तं रूपम्, तथा एव तिङन्तरूपं सिद्ध्यति। उदाहरणं पश्यामः। तत्र नृत् इति धातुः अस्ति। नृत् इति धातुः तिङ् प्रत्ययः ति, मध्ये या इति दृश्यते। या इत्येव विकरणप्रत्ययः, अतः तिङन्तरूपं नृत्यति। नृत् योगः य योगः ति। तो धातोः तिङ् प्रत्ययस्य च मध्ये दृश्यमानः प्रत्ययः विकरणप्रत्ययः। अतः धातोः अनन्तरं केवलं तिङ् प्रत्ययः योजयित्वा तिङन्तरूपं न सिद्ध्यति, तत्र
प्रत्ययः द्वयं भवति। एकः प्रत्ययः विकरणप्रत्ययः, द्वितीयः प्रत्ययः तिङ् प्रत्ययः। किन्तु अस्माभिः स्मर्तव्यम्, अत्र धातुः प्रथमं वयं तिङ् प्रत्ययः एव योजयामः, तदनन्तरमेव विकरणप्रत्ययः योजयामः। धातुः विकरणप्रत्ययः तदनन्तरं तिङ् प्रत्ययः इति न, अत्र सोपानानि सन्ति। तत् आश्रित्य तत् अनुसृत्य किं करणीयं, धातुः आदौ, तदनन्तरं तिङ् प्रत्ययः योजनीयं, तदनन्तरमेव विकरणप्रत्ययः योजनीयम्। एतावता किमपि संशयः अस्ति वा? किमपि अस्ति चेत् पृच्छन्तु। नास्ति भगिनि। अस्तु, धन्यवादः। नमस्ते मधुमति एकः भगिनी। उदाहरणं कस्मिन् विषये भगिनि? प्रथमं तिङ् प्रत्यय योजनीयं, अनन्तरं विकरण प्रत्यय योजनीयम् इति। तत्रैव अस्ति किल, तादृशमेव प्रथमं नृत् धातुः स्वीकुर्वन्तु, तदनन्तरं ति योजयतु। द्वितीयसोपाने किं करणीयम्, अत्र यकारः अपि मध्ये योजनीयम्। नृत् प्लस् ति, प्रथमं नृत् प्लस् ति, प्रथमं नृत् ति इत्येव भवति। तदनन्तरं मध्ये विकरणप्रत्ययः यकारः योजनीयम्। आं भगिनि, धन्यवादः। विकरणप्रत्यय प्रत्येकस्य गणस्य भिन्नं भिन्नं वा? दश गणानि सन्ति। आम्, अग्रिम स्लैड् मध्ये एतत् सर्वम् आगच्छति। प्रथमं जानन्तु, आदौ जानन्तु, तत्र विकरणप्रत्ययः इति कश्चन प्रत्ययः अपि मध्ये भवति। अत्र सोपानि सन्ति, धातुः योगः तिङ् प्रत्ययः, तदनन्तरं द्वितीयसोपाने धातुः योगः विकरणप्रत्ययः, तदनन्तरं तिङ् प्रत्ययः, तादृशं भवति इति। एकनिमिषं क्षम्यताम्, अत्र कोऽपि जूम् लिङ्क् पृच्छन्ति। क्षम्यताम्, एकनिमिषम्। क्षम्यताम्, अस्तु। अतः भिन्नेषु गणेषु विकरणप्रत्ययः भिन्नाः भवन्ति। तस्मिन् विषये अनन्तरं पश्यामः। अत्र कर्तृप्रयोगस्य लट्लकारे क्रियापदं भागत्रये विभज्यते। इदानीमेव वयं दृष्टवन्तः, त्रयः भागाः सन्ति इति। के? धातुः, तदनन्तरं विकरणप्रत्ययः, तदनन्तरं तिङ् प्रत्ययः। अत्र धातुः किं सूचयति? धातुः अर्थं निर्दिशति, अर्थं सूचयति। अत्र पट् इति धातुः अस्ति चेत् अत्र पठनक्रिया इति अर्थं बोधयति। अत्र अ इति विकरणप्रत्ययः, तत् किं सूचयति? गणं निर्दिशति। अत्र अ इति प्रत्ययः गणं निर्दिशति, गणं सूचयति। ति इति तिङ् प्रत्ययः लकारं सूचयति, लकारं विषये निर्दिशति। अतः अ इति विकरणप्रत्ययः गणं निर्दिशति, तदेव तत्र मुख्यविषयः। वयम् इदानीमेव दृष्टवन्तः नृत्यति इति किल, तत्र मध्ये य इति विकरणप्रत्ययः भवति। किन्तु अत्र पट् धातुः, तस्य विकरणप्रत्ययः अकारः,
अतः इदानीं वयं किम् अवगन्तुं शक्नुमः? तत् भिन्नः गणः, अत्र नृत् इति धातुः भिन्नः गणः, पट् इति धातुः भिन्नः गणः इति। कथं वयं ज्ञातुं शक्नुमः? अत्र विकरणप्रत्यये भेदः अस्ति। नृत् इति धातोः विकरणप्रत्ययः यकारः, किन्तु पट् इति धातोः विकरणप्रत्ययः अकारः। अतः विकरणप्रत्ययः एव भिन्नः भवति इति कारणेन भिन्नगणेषु भवति इति वयं ज्ञातुं शक्नुमः। अत्र भिन्नेषु गणेषु भिन्नाः विकरणप्रत्ययाः भवन्ति। अतः एव अत्र 10 गणाः सन्ति किल, सर्वे जानन्ति इति मन्ये। अत्र 10 गणाः सन्ति। 10 गणाः सन्ति इत्युक्ते किम्? अत्र 10 विकरणप्रत्ययाः अपि सन्ति इति अर्थः। अत्र वस्तुतः 10 विकरणप्रत्ययाः सन्ति इति कारणेन एव 10 गणाः अस्ति, 10 गणाः सन्ति। अतः वस्तुतः विकरणप्रत्ययानां भेदेन 10 गणाः निर्मीयन्ते। अत्र प्रत्येकस्य गणस्य एकः विकरणप्रत्ययः अस्ति। इदानीमेव वयं दृष्टवन्तः किल, पट् धातोः विकरणप्रत्ययः अकारः इति। तस्य गणः किम् इत्युक्ते भ्वादिगणः। चिन्ता मास्तु, इदानीं केवलं शृण्वन्तु। पट् इति धातुः भ्वादिगणस्य धातुः। भ्वादिगणस्य विकरणप्रत्ययः अकारः। अतः प्रत्येकस्य गणस्य सर्वेषां धातूनां रूपाणि समानानि भवन्ति। अत्र भ्वादिगणस्य सर्वेषु धातुषु वयं पश्यामः चेत् किं भवति इत्युक्ते रूपाणि समानानि दृश्यन्ते। उदाहरणं जप् जपति, चर् चरति, रट् रटति, नट् नटति। पट् अपि भ्वादिगणस्य धातुः एव, पठति। अत्र रूपाणि समानानि भवन्ति, क्रियापदानि रूपाणि समानानि भवन्ति। अतः वयं विकरणप्रत्ययः कस्य गणस्य विकरणप्रत्ययः इति वयं जानीमः चेत् वयं तस्य रूपाणि कथं भवति, धातोः रूपाणि तस्मिन् गणे कथं भवति इति वयम् ऊहं कर्तुं शक्नुमः। किमपि संशयः अस्ति वा? स्पष्टं वा? भगिनी, विकरणशब्दस्य विग्रहवाक्यं कथं भवति? अत्र विकरणप्रत्ययः इति अस्ति खलु। विकरणप्रत्ययः इत्युक्ते एकः प्रत्ययः, सः विकरणशब्दस्य कथं भवति इति, किमर्थं तस्य नाम विकरणप्रत्यय इति दत्तमिति? किं भगिनि? किमर्थं तस्य नाम विकरणप्रत्ययः इति दत्तमस्ति इति? तत्र धातुपाठे तादृशमेव भवति। अत्र विकरण इत्युक्ते किम्? अत्र प्रत्ययः तत्र योजयित्वा वयं किं प्राप्नुमः? अत्र धातोः अनन्तरमेव विकरणप्रत्ययः भवति किल। तत्र विकरणप्रत्ययः योजयित्वा वयं किं ज्ञातुं शक्नुमः? गणम् एव किल। अत्र विग्रहवाक्यम् इत्युक्ते किं वदामः? विशिष्टरीत्या कार्यं करोति इति किमपि अर्थं भवति वा? तादृशमपि भवति। तादृशमपि वयं वक्तुं शक्नुमः। अस्तु भगिनि, धन्यवादः। एकवारमपि अहं दृष्ट्वा वदामि, तत्र तस्मिन् विषये किञ्चित् स्पष्टं भवति किल। अग्रिमसप्ताहे अहं वक्ष्यामि। किन्तु इदानीं स्मरन्तु, विकरणप्रत्ययः इत्युक्ते तस्य कार्यं किम् इत्युक्ते गणं निर्दिशति, तदेव तस्य कार्यम्।
अत्र एकनिमिषम् अत्र वयं अत्र 10 गणाः सन्ति। अत्र प्रत्येकस्य गणस्य नाम तस्य गणस्य प्रथमधातुम् अनुसृत्य निर्मितम् अस्ति। तस्मिन् विषये वयं पश्यामः इदानीम्। अतः प्रथमगणः, द्वितीयगणः, तृतीयगणः तादृशं न वदामः, किन्तु प्रथमगणः इत्युक्ते भ्वादिगणः, द्वितीयगणः इत्युक्ते अदादिगणः। एतादृशं वयं स्मरन्ति चेत् वरम्। अतः भ्वादिगणः इति नाम कथं भवति? तस्य गणस्य प्रथमः धातुः भू धातुः। भू आदिः, आदिः इत्युक्ते एक्सेट्रा। यथा तस्मिन् गणे भू धातुः अस्ति तादृशम् अन्ये धातवः अपि तत्र सन्ति इति अर्थः। पट् धातुः, खाद्, क्रीड्, ये सर्वे अपि भ्वादिगणस्य धातुः। यथा भू धातुः अस्ति तथा अन्ये धातवः अपि तत्र सन्ति इति अर्थः। अतः भू योगः आदिः भ्वादिः। अत्र विकरणप्रत्ययः पट् धातुः अपि भ्वादिगणस्य धातुः एव, किन्तु वयम् अ इति दृष्टवन्तः। तस्य मूलरूपं, विकरणप्रत्ययस्य मूलरूपम् इति अस्ति। तत् किम् इत्युक्ते भ्वादिगणस्य मूलरूपं शप्। शप् कथम् अ इति भवति इति अग्रिम स्लैड् मध्ये अस्ति, अनन्तरं पश्यामः। किन्तु इदानीं जानन्तु भ्वादिगणस्य विकरणप्रत्ययस्य मूलरूपं शप्। तस्य विकरणप्रत्ययः अ इति। अदादिः तत्रापि तादृशमेव। प्रथमः धातुः अद्, तत्र अदादिगणे प्रथमः धातुः अद्, अद् योगः आदिः अदादिः। तत्र विकरणप्रत्ययः इति नास्ति। तत्र भवति किन्तु तस्य लोपः भवति। अतः इदानीं जानन्तु अदादिगणस्य विकरणप्रत्ययः इति किमपि नास्ति इति। जुहोत्यादिः तस्य तस्मिन् गणे प्रथमधातुः हू धातुः। किन्तु किम् अस्ति तत्र जुहोति इति अस्ति। जुहोति हू धातोः लट्लकाररूपं। प्रथमपुरुष एकवचने लट्लकाररूपं जुहोति। अतः एतस्मिन् गणे एव नाम किञ्चित् भिन्नः अस्ति। अत्र भ्वादिगणे धातुः एव भवति नाम, अद्यपि नाम एव, तस्य गणस्य नाम, प्रथमधातोः नाम। किन्तु जुहोत्यादिः तत्र लट्लकाररूपं स्वीकृत्य तस्य नाम भवति। अतः जुहोति योगः आदिः जुहोत्यादिः इति। अन्येषु गणेषु तस्य धातुः एव, प्रथमधातुः एव भवति। दिवादि, दिव् धातुः प्रथमधातुः, अतः दिव्योगः आदिः दिवादिः। तादृशं स्वादिः सु इति प्रथमधातुः। तुदादिगणे तुद्, रुदादिगणे रुद्, तनादिगणे तन्, क्रयादिगणे क्री, चुरादिगणे चुर्। सर्वेषु गणेषु तस्य प्रथमः धातुः एव नाम भवति। केवलं तृतीयगणे जुहोत्यादिगणे तस्य लट्लकाररूपं तस्य गणस्य नाम भवति। किमपि संशयः अस्ति वा? एतावता किमपि संशयः अस्ति चेत् पृच्छन्तु। एतादृशं गणानां नामानि भवन्ति। अत्र भ्वादिगणे द्वितीय वा तृतीयगणे विकरण नास्ति तर्हि अत्र भेदं किम् अस्ति एतयोः धातवोः? जुहोत्यादिगणे द्वित्वं भवति। द्वित्वं भवति।
तस्मिन् विषये अहम् अनन्तरं वदामि। अस्तु किन्तु जानन्तु जुहोत्यादि उदाहरणं दादातु, ददाति, अत्र द इति भवति, द्वित्वं भवति, दकारस्य द्वित्वं भवति। अतः वयं ज्ञातुं शक्नुमः अत्र अदादिगणे अस् इति धातुः अस्ति। अस् योगः ति, विकरणप्रत्ययः मध्ये किमपि नास्ति, अस्ति। अतः अस्ति ददाति भेदः अस्ति किल। अतः जुहोत्यादिगणे द्वित्वं भवति। बी धातुः बिबेति तादृशम्। अस्तु, अत्र भ्वादिगणे षट्षष्टिः अधिक शताधिक सहस्रं 1166 धातवः सन्ति। आदादिगणे सप्तसप्ततिः, जुहोत्यादिगणे 26, दिवादिगणे 63 धातवः सन्ति। 38 तादृशं तत्र 74 धातवः सन्ति। 25, 10, 71, 950 धातवः चुरादिगणे सन्ति। अत्र पश्यन्तु, भ्वादिगणे अत्र क्षम्यतां, भ्वादिगणे 1166 धातवः सन्ति। चुरादिगणे 509 धातवः सन्ति। केवलं वादिगणस्य चुरादिगणस्य धातवः जानीमः चेत् वयं 1600 धातवः जानीमः इति अर्थः किल। अतः वादिगणः चुरादिगणः मुख्यगणाः भवन्ति। इदानीं वयं पश्यामः कथं मूलरूपं किं भवति, विकरणप्रत्ययः किं सिद्ध्यति, कथं सिद्ध्यति इति पश्यामः। अत्र भ्वादिगणस्य धातुः क्षम्यतां, वादिगणे विकरणप्रत्ययस्य मूलरूपं शप्। तत्र शकारस्य पकारस्य लोपः भवति। तत्र नियमः अस्ति, सूत्रम् अस्ति। तत् सूत्रम् अनुसृत्य शकारस्य पकारस्य लोपः भवति। अतः केवलम् अकारः अवशिष्यते। अतः यद्यपि मूलरूपं शप् इति भवति वादिगणे, तस्य विकरणप्रत्ययः अकारः एव। वयं धातोः अनन्तरं मूलरूपं न योजयामः, केवलं विकरणप्रत्ययः एव योजयामः। अतः आ एव विकरणप्रत्ययः। अत्र मुद् इति धातुः अस्ति। तत्र मुद् योगः अ योगः ति, मोदति इति भवति। मुद् कथं मोदति इति भवति इति अनन्तरं पश्यामः। तत्र गुणः भवति। अत्र ई स्थाने क्षम्यताम् ऊ स्थाने ओ आगच्छति, गुणः भवति। अतः एव मुद् मोदति इति भवति। यथा भू धातोः अपि भवति इति भवति, तत्र अपि गुण एव अस्ति। भू शब्दस्य भो अस्ति परिवर्तनं, तर्हि अनन्तरम् अ यदा आगच्छति तर् भो प्लस् अ इति भव। तत्र एषोयवायावः भवति, अतः अव् इति भवति। तदनन्तरम् आम् सत्यम्। अग्रिम स्लैड् मध्ये तस्मिन् विषये सन्ति। ओके, इदानीं जानन्तु अत्र मु इति मो इति कथं भवति इत्युक्ते गुणकार्यं भवति, अतः एव। अदादिगणे विकरणप्रत्ययः शप् इति भवति, किन्तु तस्य लोपः भवति इति कारणेन विकरणप्रत्ययः किमपि नास्ति। अस् इति धातुः, अत्र अस् योगः ति, मध्ये विकरणप्रत्ययः किमपि नास्ति, अतः अस्ति एव। जुहोत्यादि अपि तादृशमेव। शप् इति आसीत्, किन्तु तस्य लोपः भवति, अतः विकरणप्रत्ययः किमपि नास्ति। दा इति धातुः स्वीकुर्मः चेत् तत्र ददा
योगः ति एव, मध्ये विकरणप्रत्ययः किमपि नास्ति। अत्र दा ददा इति कथं भवति इति अपि वयम् अनन्तरं पश्यामः। तत्र द्वित्वं भवति अतः एव। दिवादिगणस्य विकरणप्रत्ययस्य मूलरूपं श्यन्। तत्रापि शकारस्य नकारस्य लोपः भवति, केवलं यकारः अवशिष्यते, यकारः योगः अकारः। अतः कुप् इति धातुः, कुप् योगः य योगः ति कुप्यति। स्वादिगणे श्नु इति मूलरूपं। तत्र विकरणप्रत्ययः नु एव अवशिष्यते, शकारस्य लोपः तत्र भवति, नु नो इति भवति। अतः विकरणप्रत्यये एव परिवर्तनं भवति, नु इति प्रत्ययः नो इति भवति इति। तत्रापि सूत्रम् अस्ति इति कारणेन एव तादृशं भवति, नु नो इति भवति। शक् इति धातुः, अतः शक् योगः नो योगः ति, शक्नोति। अतः स्मरन्तु, तत्र नु नो इति भवति, अतः नो इत्येव तत्र लेखनीयं, नु इति न, शक् नो ति। तुदादिगणस्य मूलरूपं शकारः, तत्रापि शकारस्य लोपः भवति, अतः केवलम् आ अवशिष्यते। नुद् इति धातुः, नुद् योगः अयोगः ति, नुदति। रुदादिः, तत्र श्नम् इति मूलरूपं। तत्रापि शकारस्य मकारस्य लोपः भवति, केवलं न अवशिष्यते। चिद् इति धातुः, किन्तु तत्र विकरणप्रत्ययः धातोः मध्ये एव भवति। अत्र धातोः अनन्तरं न भवति। पूर्वस्य गणेषु पश्यन्तु, तत्र किम् अस्ति, विकरणप्रत्ययः अस्ति, किन्तु धातोः अनन्तरम् एव भवति, धातोः परः भवति। किन्तु रुदादिगणे नकारः मध्ये भवति, धातोः मध्ये एव भवति। तत्र किमपि विशिष्टकार्यं भवति इति कारणेन तादृशं नकारः मध्ये भवति, धातोः मध्ये। अतः चिनत्ति इति भवति। अत्र जष्ट्वसन्धिना क्षम्यतां, करिच इति भवति। अतः प्रथमवर्णः तत्र आदेशः भवति, तकारः, दास्थाने त भवति, अतः एव चिनत्ति इति भवति। तनादिगणस्य मूलरूपं, विकरणप्रत्ययस्य मूलरूपम् उ। तत्रापि उ ओ इति भवति। यथा स्वादिगणे नु नो इति भवति, तादृशं तनादिः गणे अपि किं भवति, उ ओ इति भवति। तृण इति धातुः, तत्र मध्ये ओकारः विकरणप्रत्ययः भवति, अतः तृणोति। क्रयादिगणे श्ना इति विकरणप्रत्ययस्य मूलरूपं। न इति विकरणप्रत्ययः, शकारस्य लोपः भवति, अतः केवलं न अवशिष्यते। अश् इति धातुः, अश्नाति। चुरादिगणे शप् अपि अस्ति, तस्मात् पूर्वं निच् प्रत्ययः अपि भवति, अतः अय इति श्रूयते। किमर्थम् अय इति भवति, अनन्तरं स्लैड् मध्ये अस्ति, किन्तु इदानीं जानन्तु, अत्र निच् इति निच् प्रत्ययस्य स्थाने ऐ इति भवति, तदनन्तरं शप् प्रत्ययः अकारः योजयित्वा अय इति भवति, सिद्ध्यति। कत् इति धातुः, तत्रापि मध्ये अय इति विकरणप्रत्ययः भवति, अतः कथयति। अत्र पश्यन्तु, भ्वादिगणे अपि विकरणप्रत्ययः अकारः अस्ति, तुदादिगणे अपि विकरणप्रत्ययः अकारः अस्ति। अत्र वयं
कथं ज्ञातुं शक्नुमः? मोदति नुदति इति अस्ति। तत्र एव भेदः गुणकार्ये भवति। द्वादिगणे गुणः भवति, अतः मु मो इति भवति, किन्तु तुदादिगणे गुणकार्यं न भवति, अतः नु नो इति एव भवति। नुदति नु नो इति न भवति, नु नु इति एव भवति। तादृशं वयं विकरणप्रत्ययः समानं भवति चेदपि वयं ज्ञातुं शक्नुमः कुत्र गुणकार्यं भवति, कुत्र गुणकार्यं न भवति इति दृष्ट्वा वयं ज्ञातुं शक्नुमः कस्य गणे एषः धातुः अस्ति इति। किमपि संशयः अस्ति वा? भगिनी, तद् छिनत्ति इति कथं भवति, पुनः वक्तुं शक्यते वा? अत्र सिद्ध इति धातुः, तस्य विकरणप्रत्ययः नकारः। अत्र श्नम् इति मूलरूपम्। अत्र अन्ते मकारः अस्ति, नम् इति अस्ति। अन्ते मकारः अस्ति इति कारणेन मित् प्रत्ययः इत्युक्ते मध्ये एव भवति। अत्र नकारः इति मित् प्रत्ययः इति कारणेन तत्र टित् कित् मित् इति अस्ति, तत्र इदानीं न प्रविशामः। केवलं जानन्तु अत्र मकारः अन्ते अस्ति। मकारः अन्ते अस्ति इति कारणेन मित्। मित् इत्युक्ते धातोः मध्ये एव भवति इति अर्थः। अतः नकारः धातोः मध्ये, अत्र छिद् इति अस्ति, चकारः दकारस्य मध्ये, क्षम्यतां, छि दकारः मध्ये एव भवति। छिद् योगः न योगः ति इति न भवति, तत्र धातोः मध्ये एव भवति। अतः छिनद् योगः ति। अत्र करीच इत्यनेन दकारस्य स्थाने प्रथमः वर्णः आदेशः भवति, अतः छिनत् योगः ति, छिनत्ति इति सिद्ध्यति। अस्तु भगिनि, धन्यवादः। किमपि प्रश्नाः सन्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। भगिनी, भुवादिगणे सर्वत्र यथा भवती उक्तवती मुद् मोदति इति भवति, तदा एव सर्वत्र भवति वा, नास्तु किल? किमर्थं भवति? भूधातोः भवति इत्येव भवति किल? अत्र सन्धिकार्यमपि भवति किल? अत्र सन्धिकार्यं भवति। अत्र भूधातुः, एकनिमिषं, तत्रापि धातवः वयं भवती जानामि इति मन्ये, जानाति इति मन्ये। निजन्तकक्षायाम् अत्र अजन्तदातवः हलन्तदातवः इति दृष्टवन्तः किल? स्मरति वा? अत्र भू इति अजन्तधातुः। किमर्थं? तत्र धातोः अन्ते स्वरः अस्ति, भू, बकारः योगः उ। अतः तत्र एकमपि सोपानं भवति, एचोय वायावः इति सन्धिकार्यं भवति, अतः भवति इति भवति तत्र। किन्तु तत्र मुद् इति हलन्तदातवः। हलन्तदातवः इत्युक्ते तस्मिन् विषये अहम् अग्रिमसप्ताहे अग्रिमकक्षायां वदामि। अतः अत्र मुद् इति अस्ति, मुद् इति हलन्तधातुः, भू इति अजन्तधातुः, अतः एव मुद् मोदति इति भवति, भूधातुः भवति इति भवति। अत्र एचोयवायावः इति मुद् धातौ न भवति, किन्तु एचोयवायावः इति तत्र भूधातौ भवति इति कारणेन तत्र एव भेदः। अत्र अजन्तधातुः इत्युक्ते अत्र एचोयवायावः इति एकः सन्धिः भवति। अत्र मुद् धातुः अजन्तधातवः, क्षम्यतां, मुद् धातुः हलन्तधातवः इति कारणेन तत्र एचोयवायावः इति न भवति, केवलं गुणकार्यमेव भवति।
अतः मू स्थाने ऊ स्थाने वो इति भवति तावदेव। अत्र एचोयवायवः इत्यस्य अवकाशः एव नास्ति। अस्तु अग्रिमसप्ताहे एतस्मिन् विषये वयं चर्चां कुर्मः। अजन्तधातुः इत्युक्ते किं, हलन्तधातुः इत्युक्ते किं, तस्मिन् समये स्पष्टं भवति। इदानीं चिन्ता मास्तु। इदानीं जानन्तु अत्र मुद् इति हलन्तधातुः, अतः एव गुणकार्यं भवति इति कारणेन मू मो इति भवति इति। धन्यवादः। अस्तु, वयं इदानीं तत्र एव स्थगयामः वा? अग्रिमसप्ताहे समयः जातः, स्थगयामः। कोऽपि मङ्गलश्लोकं वक्तुम् इच्छति वा? मङ्गलश्लोकं कोऽपि वदति वा? अहं वक्तुमिच्छामि। अस्तु। कुत्र लिखितम् अस्ति वा? सर्वे भवन्तु सुखिनः। अस्तु अस्तु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। धन्यवादः भगिनी। धन्यवादः महोदये। धन्यवादः।